श्रीभ्रमराम्बिकाष्टकम्। चाञ्चल्यारुणलोचनाञ्चितकृपां चन्द्रार्कचूडामणिं चारुस्मेरमुखां चराचरजगत् संरक्षणीं तत्पदां चञ्चम्पकनासिकाग्रविलसन् मुक्तामणिरञ्जितां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। कस्तूरीतिलकाञ्चितेन्दुविलसत्प्रोद्भासि फालस्थलीं कर्पूरद्रवमिश्रचूर्णखदिरामेदोल्लसत् द्वीपिकां लीलापाङ्गतरङ्गितैरधिकृपासारैरत्नतानन्दिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। राजन्मत्तमराळमन्दगमनां राजीवपत्रेक्षणां राजीवप्रभवादिदेवमकुटां राजत्पदाम्भोरुहां राजीवायतपत्रमण्डितकुचां राजाधिराजेश्वरीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। षट्ताराङ्गणदीपिकां शिवसतीं षड्वैरिवर्गापहां षट्चक्रान्तरसंस्थितां वरसुधां षड्योगिनी वेष्टितां षट्चक्रांचितपादुकां चितपदां षड्भावगां षोडशीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। श्रीनाथादृतपालितत्रिभुवनां श्रीचक्रसञ्चारिणीं गानासक्तमनोजयौवनलसत् गन्धर्वकन्यादृतां दीनानामतिवेलभाग्यजननीं दिव्याम्बरालङ्कृतां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। लावण्याधिकभूषिताङ्गलतिकां लाक्षालसद्रागिणीं सेवायातसमस्तदेववनितां सीमन्तभूषान्वितां भावोल्लासवशीकृतप्रियतमां भण्डासुरच्छेदिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। धन्यां सोमविभावनीयचरितां धाराधरस्यामलां मुन्याराधनमेदिनीं सुमहतां मुक्तिप्रदानव्रतां कन्यापूजनसुप्रसन्नहृदयां काञ्चीलसन्मध्यमां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। कर्पूरागुरुकुङ्कुमाङ्कितकुचां कर्पूरवर्णान्वितां कष्टोत्कृष्टसुकृष्टकर्मदहनां कामेश्वरी कामिनीं कामाक्षीं करुणारसार्द्रहृदयां कल्पान्तरस्थायिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। गायत्रीं गरुडध्वजां गगनगां गान्धर्वगानप्रियां गम्भीरां गजगामिनीं गिरिसुतां गन्धाक्षतालङ्कृतां गङ्गागौतमगर्गसन्नुतपदां गां गौतमीं गोमतीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। श्रीमदादिशङ्कराचार्य विरचित श्रीभ्रमराम्बिकाष्टकम्।